श्रीकात्यायनी स्तोत्रम्। चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च सुभदा देवी दानवघातिनी। वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्वनीं। स्वर्णवर्णामाज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि। पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवली विभूषितनिम्ननाभिं काञ्चनाभां वराभयपद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तुते। पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तुते। परमानन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तुते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचिन्तां विश्वातीतां कात्यायनसुते नमोऽस्तुते। काम्बीजा कामजपानन्दा काम्बीजजपतोषिता काम्बीजजपाशक्तां कां सन्तुता काङ्कारहर्षणीं कां धनदां धनमानसां काम्बीजजपकारिणीं काम्बीजतपमानसां कामकारिणीं कामसूत्रपूजितां काम्बीजधारिणीं कीं कूं कः कौ कः ठः छः स्वाहारूपिणी कात्यायनी मुखं पातु कां स्वाहा स्वरूपणी। ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया च भगमालिनी। चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च सुभदा देवी दानवघातिनी। वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्वनीं। स्वर्णवर्णामाज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि। पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवली विभूषितनिम्ननाभिं काञ्चनाभां वराभयपद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तुते। पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तुते। परमानन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तुते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचिन्तां विश्वातीतां कात्यायनसुते नमोऽस्तुते। काम्बीजा कामजपानन्दा काम्बीजजपतोषिता काम्बीजजपाशक्तां कां सन्तुता काङ्कारहर्षणीं कां
धनदां धनमानसां कामबीजजपकारिणीं कामबीजतपमानसां कामकारिणीं कामसूत्रपूजितां कामबीजधारिणीं काम कीं कूं कः कौ कः ठः छः स्वाहारूपिणी कात्यायनी मुखं पातु काम काम स्वाहा स्वरूपणी ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया च भगमालिनी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च सुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्वनीं स्वर्णवर्णामाज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवलीविभूषितनिम्ननाभिं काञ्चनाभां वराभयपद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तु ते पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते परमानन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचिन्तां विश्वातीतां कात्यायनसुते नमोऽस्तु ते कामबीजा कामजपानन्दा कामबीजजपतोषिता कामबीजजपाशक्तां काम सन्तुता काङ्कारहर्षणीं काम धनदां धनमानसां कामबीजजपकारिणीं कामबीजतपमानसां कामकारिणीं कामसूत्रपूजितां कामबीजधारिणीं काम कीं कूं कः कौ कः ठः छः स्वाहारूपिणी कात्यायनी मुखं पातु काम काम स्वाहा स्वरूपणी ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया च भगमालिनी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च सुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्वनीं स्वर्णवर्णामाज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवलीविभूषितनिम्ननाभिं काञ्चनाभां वराभयपद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तु ते पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते परमानन्दमयी देवी परब्रह्म परमात्मा
परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तुते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रेतां विश्वचिन्तां विश्वातीतां कात्यायनसुते नमोऽस्तुते। काम्बीजा कामजपानन्दा काम्बीजजपतोषिता काम्बीजजपाशक्तां कां सन्तुदा काङ्कारहर्षणीं कां धनदां धनमानसां काम्बीजजपकारिणीं काम्बीजतपमानसां कामकारिणीं कामसूत्रपूजितां काम्बीजधारिणीं कीं कूं कः कौ कः ठः छः स्वाहारूपिणी कात्यायनी मुखं पातु कां स्वाहा स्वरूपणी ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया च भगमालिनी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च सुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्वनीं स्वर्णवर्णामाज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि। पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवलीविभूषितनिम्ननाभिं काञ्चनाभां वराभयपद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तुते। पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तुते। परमानन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तुते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रेतां विश्वचिन्तां विश्वातीतां कात्यायनसुते नमोऽस्तुते। काम्बीजा कामजपानन्दा काम्बीजजपतोषिता काम्बीजजपाशक्तां कां सन्तुदा काङ्कारहर्षणीं कां धनदां धनमानसां काम्बीजजपकारिणीं काम्बीजतपमानसां कामकारिणीं कामसूत्रपूजितां काम्बीजधारिणीं कीं कूं कः कौ कः ठः छः स्वाहारूपिणी कात्यायनी मुखं पातु कां स्वाहा स्वरूपणी ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया च भगमालिनी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च सुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्वनीं स्वर्णवर्णामाज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि। पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां
त्रिवली विभूषित निम्ननाभिं काञ्चनाभां वराभयपद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तु ते। पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परमानन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचिन्तां विश्वातीतां कात्यायनसुते नमोऽस्तु ते। काम्बीजा कामजपानन्दा काम्बीजजपतोषिता काम्बीजजपाशक्तां कां सन्तुदा काङ्कारहर्षणीं कां धनदां धनमानसां काम्बीजजपकारिणीं काम्बीजतपमानसां कामकारिणीं कामसूत्रपूजितां काम्बीजधारिणीं कां कूं कः कौ कः ठः छः स्वाहारूपिणी कात्यायनी मुखं पातु कां स्वाहा स्वरूपणी ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया च भगमालिनी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च सुभदा देवी दानवघातिनी। वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्वनीं स्वर्णवर्णामाज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि। पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवली विभूषित निम्ननाभिं काञ्चनाभां वराभयपद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तु ते। पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परमानन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचिन्तां विश्वातीतां कात्यायनसुते नमोऽस्तु ते। काम्बीजा कामजपानन्दा काम्बीजजपतोषिता काम्बीजजपाशक्तां कां सन्तुदा काङ्कारहर्षणीं कां धनदां धनमानसां काम्बीजजपकारिणीं काम्बीजतपमानसां कामकारिणीं कामसूत्रपूजितां काम्बीजधारिणीं कां कूं कः कौ कः ठः छः स्वाहारूपिणी कात्यायनी मुखं पातु कां स्वाहा स्वरूपणी ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया च भगमालिनी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च सुभदा देवी दानवघातिनी। वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्वनीं स्वर्णवर्णामाज्ञाचक्रस्थितां
षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि। पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवलीविभूषितनिम्ननाभिं काञ्चनाभां वराभयपद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तु ते। पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परमानन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचिन्तां विश्वातीतां कात्यायनसुते नमोऽस्तु ते। काम्बीजा कामजपानन्दा काम्बीजजपतोषिता काम्बीजजपाशक्तां कां सन्तुता काङ्कारहर्षणीं कां धनदां धनमानसां काम्बीजजपकारिणीं काम्बीजतपमानसां कामकारिणीं कामसूत्रपूजितां काम्बीजधारिणीं कां कूं कः कौ कः ठः छः स्वाहारूपिणी कात्यायनी मुखं पातु कां स्वाहा स्वरूपणी ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया च भगमालिनी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च सुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्वनीं स्वर्णवर्णामाज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि। पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवलीविभूषितनिम्ननाभिं काञ्चनाभां वराभयपद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तु ते। पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तु ते। परमानन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तु ते। विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचिन्तां विश्वातीतां कात्यायनसुते नमोऽस्तु ते। काम्बीजा कामजपानन्दा काम्बीजजपतोषिता काम्बीजजपाशक्तां कां सन्तुता काङ्कारहर्षणीं कां धनदां धनमानसां काम्बीजजपकारिणीं काम्बीजतपमानसां कामकारिणीं कामसूत्रपूजितां काम्बीजधारिणीं कां कूं कः कौ कः ठः छः स्वाहारूपिणी कात्यायनी मुखं पातु कां स्वाहा स्वरूपणी ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु
जया च भगमालिनी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च सुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्वनीं स्वर्णवर्णामाज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवलीविभूषितनिम्ननाभिं काञ्चनाभां वराभयपद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तुते पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तुते परमानन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तुते विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचिन्तां विश्वातीतां कात्यायनसुते नमोऽस्तुते काम्बीजा कामजपानन्दा काम्बीजजपतोषिता काम्बीजजपाशक्तां कां सन्तुदा काङ्कारहर्षणीं कां धनदां धनमानसां काम्बीजजपकारिणीं काम्बीजतपमानसां कामकारिणीं कामसूत्रपूजितां काम्बीजधारिणीं कां कीं कूं कः कौ कः ठः छः स्वाहारूपिणी कात्यायनी मुखं पातु कां स्वाहा स्वरूपणी ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया च भगमालिनी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च सुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्वनीं स्वर्णवर्णामाज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवलीविभूषितनिम्ननाभिं काञ्चनाभां वराभयपद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तुते पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तुते परमानन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तुते विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचिन्तां विश्वातीतां कात्यायनसुते नमोऽस्तुते काम्बीजा कामजपानन्दा काम्बीजजपतोषिता काम्बीजजपाशक्तां कां सन्तुदा काङ्कारहर्षणीं कां धनदां धनमानसां
कामबीजजपकारिणीं कामबीजतपमानसाम् कामकारिणीं कामसूत्रपूजितां कामबीजधारिणीं काम कीं कूं कः कौ कः ठः छः स्वाहारूपिणी कात्यायनी मुखं पातु काम काम स्वाहा स्वरूपणी ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया च भगमालिनी चन्द्रहासोज्ज्वलकरा शार्दूलवरवाहना कात्यायनी च सुभदा देवी दानवघातिनी वन्दे वाञ्छितमनोरथार्थाय चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां कात्यायनीं यशस्वनीं स्वर्णवर्णामाज्ञाचक्रस्थितां षष्ठदुर्गां त्रिनेत्रां वराभीतकरां सगपदधरां कात्यायनसुतां भजामि पटाम्बरपरिधानां स्मेरमुखीं नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रसन्नवदनां पल्लवाधरां कान्तकपोलां तुङ्गकुचां कमनीयां लावण्यां त्रिवली विभूषितनिम्ननाभिं काञ्चनाभां वराभयपद्मधरां मुकुटोज्ज्वलां स्मेरमुखीं शिवपत्नीं कात्यायनसुते नमोऽस्तुते पटाम्बरपरिधानां नानालङ्कारभूषितां सिंहास्थितां पद्महस्तां कात्यायनसुते नमोऽस्तुते परमानन्दमयी देवी परब्रह्म परमात्मा परं शक्ति परं भक्ति कात्यायनसुते नमोऽस्तुते विश्वकर्त्रीं विश्वभर्त्रीं विश्वहर्त्रीं विश्वप्रीतां विश्वचिन्तां विश्वातीतां कात्यायनसुते नमोऽस्तुते कामबीजा कामजपानन्दा कामबीजजपतोषिता कामबीजजपाशक्तां काम सन्तुता काङ्कारहर्षणीं काम धनदां धनमानसां कामबीजजपकारिणीं कामबीजतपमानसां कामकारिणीं कामसूत्रपूजितां कामबीजधारिणीं काम कीं कूं कः कौ कः ठः छः स्वाहारूपिणी कात्यायनी मुखं पातु काम काम स्वाहा स्वरूपणी ललाटं विजया पातु मालिनी नित्यसुन्दरी कल्याणी हृदयं पातु जया च भगमालिनी।